शरीरस्य च वैद्यकेन यो अपाकरोत् तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। पृथ्वीराज महोदय अस्ति वा? गुण पर्वाणी तस्य इदानीं चित्रं भवान् पश्यति। अत्र विशेषः ये वर्तुलात् बहिः सन्ति तत्र तु विशेषः ते सन्ति षोडश। आकाशः, वायु, अग्नि, आप, पृथ्वी, कर्मेन्द्रियाणि, ज्ञानेन्द्रियाणि, मनः। अविशेषः षड्, शब्दः, स्पर्श, रूपं, रस, गन्ध, अहंकार। लिङ्गमात्रं महत्, अविशेषः प्रकृति। एवम् एतत् सर्वं विशेष अविशेष लिङ्गमात्रम् अलिङ्गम् गुणानां पर्वाणि एतानि सन्ति। एवं गुणपर्वाणि सन्ति। अन्यत् ह्यः भगिनी डाक्टर् तुलसी भगिनी पृष्टवती आसीत् चित्तस्य स्वरूपं किं कीदृशम् अस्ति, चित्तविषये अस्माभिः किं कथं तस्य ज्ञानं करणीयमस्ति, चित्तं किम् इति द्वितीयः प्रश्नः आसीत् भगिनी। तुलसी भगिनी अस्ति? डाक्टर् तुलसी इदानीं न स्यात्। अष्टाङ्गयोग विषये वयं ह्यः आरब्धवन्तः। नास्ति, आगच्छति, समीचीनं, यदा आगच्छति तदा पश्यामि। विभूतिपादः, विभूतिपादस्य ह्यः आसीत् आरम्भः। तत्र देशबन्धश्चित्तस्य धारणा, ध्यानं, समाधि एकत्र यदा त्रयं भवति तर्हि तस्य नाम संयमः। संयमस्य जयात् प्रज्ञायाः आलोकः भवति। तस्य योगस्य भूमिषु विनियोगः करणीयः भवति। एवं प्रज्ञालोकस्य एतत् त्रयं तु पूर्वेभ्य अन्तरङ्गम् अस्ति, तदपि निर्विसमाधे बहिरङ्गम्। अनन्तरम् आसीत् यदा अत्र साङ्ख्यशास्त्रे योगशास्त्रे प्रकृति अस्ति, तत्र त्रयगुणः सन्ति, तेषाम् एव अग्रे अग्रे तेषां परिणामः भवति, परिणामः नाम परिवर्तनं तत्र भवति। मूल प्रकृति अस्ति, तत्र महत्रूपेण महतः अहङ्कारः, अहङ्कारात् तत्र अन्येतस्य विकाराः। यदा स्थूल महाभूतानि भवन्ति तदा तेषाम् अपि परिणामः भवति, परन्तु तत्र भिन्नरूपेण तत्र द्रष्टुं शक्नुमः वयं। स्थूल महाभूतानां परिणामः तु धर्मलक्षण अवस्था परिणामः। धर्मपरिणामः यदा एकः धर्मः तत्र दृष्टिगतः भवति, उदितः भवति, यथा सुवर्णः अस्ति, यस्मिन् समये तत्र कुण्डलधर्मः अस्ति तदा तु कुण्डलधर्मे अस्ति, यथा तस्य रूपम् अस्ति। पूर्वमत्र पिण्डरूपेण अस्ति, अनन्तरं शलाकारूपेण अस्ति, कुण्डलरूपेण अस्ति इति धर्मपरिणामः, तस्य परिवर्तनं भवति। लक्षणपरिणामः धर्मी तु तथवत् एव तिष्ठति, तस्य इदानीं कुण्डलरूपेण अस्ति, तस्य अर्थः अस्ति पूर्वलक्षणं तस्य न दृश्यते। एवं तथा
अवस्था परिणाम क्रमशः तत्र परिवर्तन भवति एकस्मिन् क्षणे एव परिवर्तन न भवति वस्तुषु यथा घटः अस्ति सः क्रमशः पुरातना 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 भवति अस्माकं शरीरम् अस्ति पूर्वं नूतनं भवति क्रमशः वृद्धावस्थायां गच्छति परंतु अस्मिन् क्षणे कियत् पुरातनं जातं शरीरम् इति तु परिमापनं तत्र मापनं नास्ति परंतु तस्य परिणामनं जायमानम् अस्ति तादृश अवस्था परिणामः एतेषु भवति चित्तस्य कीदृशः परिणामः भवन्ति तत्र तु चित्तस्य परिणामः उक्ताः सन्ति तत्र त्रिविधा परिणामः निरोध परिणामः अस्ति यदा तत्र निरोध संस्काराणाम् उदय भवति व्युत्थान संस्काराणाम् आविर्भावः भवति व्युत्थान संस्काराः न्यूना न्यूना जायमाना भवन्ति निरोध संस्काराः प्रबलाः जायमाना भवन्ति सः तु चित्तस्य निरोध परिणामः अस्ति निरोध संस्काराणाम् उदयः भवति तादृशः तदा निरुद्धं चित्तम् अनन्तरं द्वितीयमस्ति समाधि परिणामः निरुद्ध चित्तस्य स्थिति भवति तत्र सर्वार्थता आगच्छति सर्वेषु विषयेषु वश्यता भवितुं शक्नोति तत्र सर्वार्थतातः एकाग्रतां प्रति गमनम् एषा समाधि परिणामः अस्ति निरुद्धं चित्तं तत्र इन्द्रियाणि बाह्यवृत्तयः निरुद्धा तावदेव ततः समाधि यदा भवति तर्हि एकाग्रतां प्रति चित्तं गच्छति एकाग्रता संस्कारा तस्य उदिताः भवन्ति तेषां प्रावल्यं भवति सर्वार्थता संस्काराः न्यूना भवन्ति अनन्तरम् एकाग्रता परिणामः अस्ति यदा एकाग्रं चित्तम् अस्ति तत्तु तुल्यप्रत्ययाः भवन्ति शान्तोदिताः भवन्ति शान्ता जायमाना सन्ति उदीयमाना सन्ति परन्तु समानाः प्रत्ययाः सन्ति तेषामेव पुनः पुनेन उदय भवति द्वितीयस्य उदय तृतीयस्य उदय चतुर्थस्य उदय कश्चित् स्तरः तु तेषाम् अस्ति एषा चित्तस्य एकाग्रता परिणामः अस्ति त्रिविध परिणामः चित्तस्य उक्ताः सन्ति त्रिविध एव परिणामः अन्य तत्र भूतानाम् उक्ताः सन्ति एवं चित्तस्य भूतेषु अपि तत्र शांत उदित व्यपदेश्य धर्मानुपाति धर्मी धर्मी तु तत्रैव भवति सः धर्मी अस्ति तस्मिन् परिवर्तनं न भवति तस्य धर्माणां दर्शनं भवति शांत धर्माः सन्ति ये तु भूतकालिक धर्मा उदिताः वर्तमानकालिक धर्माः अव्यपदेश्य धर्मः इदानीं न प्रत्यक्षा जाता न प्रकटिता तादृश अव्यपदेश्य धर्मः यथा सुवर्णः अस्ति तस्य शान्तधर्मः तस्य पिण्डरूपधर्मः शान्ता इदानीं पिण्डरूपेण नास्ति शलाकारूपेण तस्य यः धर्मः अस्ति सः उदिता इदानीं शलाकारूपेण दृश्यते अव्यपदेश्य धर्मः अस्ति अनन्तरकाले कुण्डलरूपं तस्य आगमिष्यति सः तु अव्यपदेश्य धर्मः अस्ति परन्तु सुवर्णः तत्रैव तिष्ठति तस्मिन् परिवर्तनं नास्ति तस्य स्वरूपे एव परिवर्तनम् अस्ति तस्य धर्मपरिवर्तनं तावत् क्रमान्यत्वं परिणामान्यत्वे हेतु यदि भिन्नक्रमेण वयं कुर्मः तर्हि तेन भिन्नपरिणाम अन्यपरिणामः आगच्छति इति वदति किमर्थम् एतत् सर्वं परिणामत्रयम् उक्तम् विभूतिनाम चर्चा इदानीं प्रचलति तदा विभूतिनां विषये वदति यदा त्रिषु परिणामेषु संयमं कुर्मः तदा अतीत अनागत ज्ञानं भवति यदा भूतेषु संयमं कुर्मः तदा भूतस्य नाम महाभूतेषु कुर्मः तर्हि तस्य स्वरूपस्य अतीतरूपं किम् आसीत् वर्तमानं किम् अस्ति अनागतं किम् अस्ति एतादृशं वृक्षे संयमं कुर्मः तदा तस्य
अतीत रूपम किम आसीत बीज रूपेण आसीत लघु पादप रूपेण आसीत वर्तमान समय तस्य यादृशं रूपम अस्ति तत् दृश्यते अनागतम अस्ति तस्य काष्ठेन वयम किमपि आसन्दम इत्यादिकं कर्तुं शक्नुमः तादृशं तस्य ज्ञानं भवति इन्द्रियाणाम् अपि तादृशं एव भवति अस्माकं अपि तादृशं भवति इति महाभूतानां सामान्येन उदाहरणम् एकं दत्तम् अनन्तरं सर्वभूतरूपज्ञानं सर्वप्राणिजालस्य शब्दानां तेषां ज्ञानं भवति इति किं वदन्ति किं वक्तुम् इच्छन्ति कस्मात् भवति शब्द अर्थ प्रत्ययानां तत्र संयमात् यदा शब्दे अर्थे तस्य प्रत्ययनं ज्ञाने तत्र इतर इतर अध्यासः अस्ति अन्येषां परस्परं संकीर्णः सन्ति इति यदा एतेषां पृथक् विभागेषु संयमं कुर्मः प्रकृति प्रत्ययाय एवं तस्य पृथक् पृथक् वयं संयमं कुर्मः तदा सर्वभूतरूपज्ञानं भवति संस्कार साक्षात्करणात् पूर्वजाति ज्ञानम् यदा संस्काराणां साक्षात्कारं कुर्मः तदा पूर्वजाति ज्ञानं भवति यत्किमपि कर्म कश्चित् करोति तस्य संस्काराः चित्ते चेतसि स्मृति रूपेण तिष्ठन्ति यदा तेषु संयमं कुर्मः तेषां साक्षात्कारं कुर्मः तर्हि कः संस्कारः कदा अत्र प्रविष्टः अस्ति अस्मिन् समये तदा पूर्वजाति ज्ञानं भवति यथा वयं सीसीटीवी द्वारा पश्यामः कस्य अत्र कदा आगमनम् आसीत् तदा समयं सूचयति अस्मिन् समये एतत् चित्रम् अत्र संगृहीतम् अस्ति तथैव अस्माकमपि चित्तमध्ये संस्काराः कर्मणां कारणतः भवन्ति किं कर्म कस्मिन् काले कृतवन्तः यदा संस्काराणां साक्षात्कारः भवति तदा पूर्वजाति ज्ञानं भवति इति वदति सूत्रकारः प्रत्ययस्य परचित्तज्ञानं यदा अन्यस्य चित्तस्य प्रत्ययविषये वयं संयमं कुर्मः तस्य चित्ते इदानीं किं ज्ञानमस्ति तति तदा तस्य चित्तस्य ज्ञानं भवति परन्तु इति वदति न च तत्सालम्बनं तस्य चित्तं कीदृशमस्ति तस्य तु आलम्बनं न भवति तस्मात् तद्विषये वयं वक्तुं न शक्नुमः अनन्तरम् अन्तर्धानम् इति एकः कश्चित् विषयः आगतः कायरूपसंयमात् तत् ग्राह्य आगतं ग्राह्यशक्तिस्तम्भे चक्षुप्रकाशासंप्रयोगे अन्तर्धानम् अस्माकं कायः अस्ति तस्य तु काचित् ग्राह्यशक्तिः अस्ति यस्मात् अन्य तत्र अस्माकं रूपस्य ग्रहणं करोति तदा योगी यदा तत्र तस्मिन् रूपे संयमं करोति तदा ग्राह्यशक्तेः स्तम्भनं करोति ग्राह्यशक्तेः स्तम्भनं करोति तर्हि अन्यस्य चक्षुप्रकाशस्य असंप्रयोगः तत्र भवति तस्य चक्षुषः प्रकाशः तत्र सम्पृक्तः न भवति सम्बद्धः न भवति तेन अन्तर्धानं भवति योगिनः तं कश्चित् अपि द्रष्टुं न शक्नोति इति अन्तर्धानम् कर्म सोपक्रमम् अस्ति निरुपक्रमम् अस्ति यस्य इदानीं फलस्य आरम्भः जातः अस्ति उपक्रमकर्म अस्ति निरुपक्रमः अस्ति यस्य फलस्य आरम्भः न जातः इदानीं पर्यन्तं परन्तु तत् फलं भोक्तव्यम् अस्ति अस्मिन् जन्मनि तादृशं कर्मस्ति यदि द्वयोः मध्ये संयमं करोति योगी तर्हि अपरान्तज्ञानं भवति कदा पर्यन्तम् एतेषां फलानि भुक्तानि भवन्ति तावत्पर्यन्तम् अस्मिन् जन्मनि अस्माकं शरीरे अस्माभिः स्थातव्यं तो एवं सः तत् ज्ञातुं शक्नोति
अथवा अरिष्टेभ्यः अपि भवति अपरांत ज्ञानम्। अरिष्टानि भिन्न भिन्न शास्त्रेषु वैद्यक शास्त्रेषु अन्यत्र अपि उक्तानि सन्ति। मैत्र्यादिषु बलानि, यदा मैत्र्यादिषु वयं संयमं कुर्मः तर्हि तादृशं बलं लभ्यते, मैत्री करुणा मुदिता उपेक्षा इत्यादिकं तादृशं बलं भवति। बलेषु हस्तिबलादीनि, यदा बले वयं संयमं कुर्मः तर्हि हस्तिसदृशं बलम् अस्ति, सिंहसदृशं बलम् अस्ति, तादृशेषु वयं योगिनः तत्र तादृशं बलं प्राप्नुवन्ति। प्रवृत्त्यालोकन्यासात्, सूक्ष्म व्यवहित विप्रकृष्ट ज्ञानम्, यदा प्रवृत्ति भवति, ज्योतिष्मति प्रवृत्ति उत्पन्ना भवति, तदा तस्य आलोकन्यासेन प्रवृत्ति ज्योतिष्मति भवति, तत्र प्रकाशयुक्ता भवति, तर्हि तस्य आलोकस्य न्यासेन सूक्ष्म व्यवहित विप्रकृष्टानां च ज्ञानं भवति। यत्किमपि वस्तु अतीव सूक्ष्मम् अस्ति, व्यवहितम् अस्ति, दूरम् अस्ति, तस्य अपि ज्ञानं भवति। भुवनज्ञानं सूर्ये संयमात्, यदा सूर्ये संयमं कुर्मः तदा भुवनस्य विषये ज्ञानं भवति, चन्द्रे संयमं कुर्मः तर्हि ताराव्यूह ज्ञानं भवति इत्यादिकं। ध्रुवे तद्गति ज्ञानं, ताराव्यूह नाम गति विषये ज्ञानं भवति यदा ध्रुवे वयं संयमं कुर्मः। नाभिचक्रे संयमं कुर्मः तर्हि कायव्यूह ज्ञानं भवति, अस्माकं शरीरस्य स्थिति कथं, शरीरस्य सर्वाणि अंगानि कार्यं कुर्वन्ति तद्विषयकं ज्ञानं भवति। कंठकूपे क्षुत्पिपासा निवृत्ति, यदा कंठकूपे संयमं करोति तर्हि क्षुधा पिपासा च निवृत्ताः भवन्ति, क्षुत्पिपासा निवृत्ति भवति कंठकूपे संयमात्। कूर्मनाड्यां यदा संयमं करोति तदा स्थैर्यं भवति, कंठकूपस्य किञ्चित् अधोभागे वक्षसि एषा कूर्मनाडी अस्ति इति योगस्य अन्यन्य आचार्या वदन्ति। मूर्धज्योतिषी सिद्धदर्शनं, यदा मूर्धज्योतिषी संयमं कुर्मः तर्हि सिद्धानां दर्शनं कुर्मः। अन्यत् उक्तं प्रातिभात् वा सर्वं, यदा प्रातिभज्ञानं भवति तदा एतत् सर्वमपि सिद्धं भवति, नाम यावत्याः सिद्धयः उक्ताः सन्ति ताः सर्वाः प्रातिभज्ञानेन अपि भवन्ति। हृदये चित्तसंवित्, यदा हृदये वयं संयमं कुर्मः तर्हि चित्तविषयकस्वरूपस्य ज्ञानं भवति। चित्तस्य ज्ञानं भवति। सत्त्वपुरुषयोर् अन्यता संकीर्णयोः प्रत्यया विशेषो भोगः, परार्थात् स्वार्थसंयमात् पुरुष ज्ञानम्। सत्त्वस्य पुरुषस्य च अत्यंत असंकीर्णयोः, एतयोः संकीर्णता तो वस्तुतः नास्ति, परंतु एतयोः संकीर्णतायाः प्रत्ययः विशेषः भवति, अस्माकं प्रतीति भवति सत्त्वस्य पुरुषस्य च। तत्र एषा प्रत्ययः किमर्थम् अस्ति, भोगः विशेष प्रत्ययः अस्ति, अस्माकं प्रतीति अस्ति, तस्य नाम एव भोगः अस्ति, परन्तु सत्त्वस्य एषा स्थितिः अस्ति परार्थात्, परार्थात् अन्यस्य कृते अस्ति, सत्त्वस्य दृश्यं यत् अस्ति तत्तु अन्यस्य कृते, स्वस्य कृते नास्ति, यतो हि तत्तु जड अस्ति। तस्मात् भवति स्वार्थ संयमात् पुरुष ज्ञानम्, यदा वयं स्वार्थे संयमं कुर्मः, नाम पुरुषः आत्मनि संयमं करोति तदा पुरुषज्ञानं भवति, तस्य स्पष्टता भवति।
यदा पुरुष ज्ञानं भवति ततः प्रातिम श्रावण वेदना दर्शा स्वाद वार्ता जायन्ते। एतत् प्रातिम ज्ञानं पूर्वं त्रयस्त्रिंशे सूत्रे उक्तं यत्र स्लाइड मध्ये प्रथमं प्रातिभाद् वा सर्वं प्रातिम ज्ञानस्य कदा उत्पत्ति भवति कदा उदय भवति यदा पुरुषे पुरुषः आत्मने संयमं करोति तदा पुरुष ज्ञानं भवति पुरुष ज्ञानेन प्रातिव ज्ञानम उदेति प्रातिभ ज्ञानेन प्रातिभ श्रावण वेदना आदर्श स्वाद वार्ता जायन्ते दिव्य गंध रूप रस स्पर्श इत्यादिनाम आस्वादः भवति। एतत् सर्वं तु समाधौ उपसर्गाः ते एते सर्वे विषयाः ये उक्ता सन्ति सर्वाः सिद्धयाः सन्ति एते तु समाधौ उपसर्गाः विघ्नरूपाः सन्ति बाधारूपाः सन्ति सिद्धयाः व्युत्थाने तु एतेषां नाम सिद्धि अस्ति यदा लोके भवति तर्हि लोकानां दृष्टौ जनानां दृष्टौ यदा विधानकालः अस्ति भोगानां भोगकालः अस्ति तदा तु एतः सिद्धयाः सन्ति समाधिनिमित्तम् उपसर्गाः विघ्नः। हाँ अन्यत् उक्तम् चित्तस्य परशरीरावेशः चित्तस्य परशरीरावेशः चित्तस्य अन्यस्मिन् शरीरे आवेशः भवति तदा बन्धकारण शैथिल्यात् यदा बन्धस्य कारणस्य शैथिल्यं भवति नव बन्धम् अस्ति अस्माकं संयोगः शरीरेण सह संयोगः सतु बन्धः कस्मात् अविद्यादि क्लेशेभ्यः संयोगः भवति तस्य यदि शैथिल्यं भवति तथा च प्रचार संवेदनात् अपि भवति तदा वदति एष परशरीरावेशः भवति। अन्यस्य शरीरे अपि तदा प्रवेशः परकाया प्रवेशः या सिद्धिः अस्ति तादृशी सिद्धि भवति। उदानजया जलपंक कंटकादिषु असंगः उत्क्रान्तिश्च अस्माकं पंच प्राणाः भवन्ति प्राण अपान समान उदान व्यानम् एवं तत्र प्राणानां कार्यमपि निश्चितम् अस्ति पंच प्राणानां तेषां स्थानमपि शरीरे निश्चितम् अस्ति आ प्राणस्य स्थानं नासिकाग्रभागतः हृदयदेशपर्यन्तम् अपानस्य नाभिदेशतः पादतलं यावत् तत्र मूत्रपुरीश त्याग इत्यादिकं सर्वम् अपानस्य कारणतः भवति समानं हृदय प्रदेशात् नाभि प्रदेशपर्यन्तम् एतस्य स्थानमस्ति समान प्राणस्य संपूर्णे शरीरे रसानां प्राप्ति प्रापणम् एतस्यैव कार्यमस्ति समान प्राणस्य उदानं कंठ प्रदेशात शिरो प्रदेश पर्यन्तं शिरो भाग पर्यन्तं एतस्य कार्यमस्ति यदा एतस्य ऊर्ध्व गति अस्ति उपरि गतिं करोति प्रयाण काले एतेन एव एष्टे उदान प्राणः एव अस्माकं शरीरस्य संबंधम् व्यष्टि प्राणेन सह कारयति सूक्ष्म शरीरेण सह बहिः यत् वयं गच्छामः तत्तु उदान प्राणस्य कारणतः उदान प्राणेन सह व्यानं संपूर्णे शरीरे व्यापकः अस्ति तस्मात् व्यानम् अस्ति अत्र वदति उदान जयात् जलपंक कंटकादिषु असंगः यदा उदान प्राणस्य जय भवति ऊर्ध्वगति एतस्य अस्ति तत्र यदा जयं प्राप्नुमः तत्र अधिकारं कुर्मः तदा
जल कंटक इत्यादिषु असंगः भवति एतत् सर्वम् अस्माकं कृते बाधां न जनयन्ति उत्क्रांति भवति उपरि गन्तुं तत्र सामर्थ्यं भवति अग्रे अपि उक्तम् अस्ति समान जया ज्वलनम् यदा समान प्राणस्य जया भवति समान प्राणस्य कार्यं रसानां संपूर्ण शरीरे प्रापणम् यदा तत्र जय भवति तर्हि सर्वत्र अस्माकं समान रूपेण उचित प्रमाणेन रसानां प्राप्ति भवति कुत्रचित् अपि रोगः न तिष्ठति तेन ज्वलनम् ज्वलनम् नाम यथा अग्निज्वलनम् अस्ति तथा नास्ति प्रकाशितं भवति अस्माकं शरीरं तस्य अर्थः सः अस्ति ज्वलनम् समान जया ज्वलनम् एवम् श्रोत्राकाशयोः संबंध संयमात् दिव्यं श्रोत्रं यदा श्रोत्रस्य आकाशयोः च संयमं कुर्मः संबंधे संयम कुर्मः तर्हि दिव्य श्रोत्रं भवति कायाकाशयोः संबंध संयमात् लघु तुल समापत्तेश्च आकाशगमनम् लघुत्वं भवति तथा च आकाशगमनम् आकाशगमनस्य तत्र कारणम् अत्र वहिरा कल्पिता वृत्तिर महाविदेहा यदा समाधिं कुर्मः संयमं कुर्मः तदा मनसः शरीरात् बहिर्देशे वयं संयमं कुर्मः संयमं कुर्मः तदा तु वृत्तिमात्रेण अस्ति केवलं काल्पनिक रूपेण अस्ति सा तु वही कल्पिता वृत्ति अस्ति तस्य नाम विदेहा वृत्ति यदा एषा वृत्ति कल्पिता नास्ति स्वाभाविकी अस्ति मनसः बहिर्देशे संयमः स्वयमेव संकल्प मात्रेण एव शक्यं यदा भवति तदा एषा बहिर्कल्पिता वृत्ति भवति एषा महाविदेहा महाविदेहा वृत्ति यदा भवति तदा प्रकाशावरण क्षय भवति प्रकाश आवरणस्य क्षय भवति अत्र भूतजय इन्द्रियजय महाभूता नाम पंचविध एवं स्वरूपम् अस्ति तस्य वयं पंच क्रमा नाम रूपं वदामः वक्तुं शक्नुमः यथा स्थूल रूपम् अस्ति स्थूलभूतम् पृथ्वी आदि भूतानाम् आकारः अस्ति स्थूलाकारः अस्ति जलम् अस्ति यद् दृश्यते स्थूलम् स्वरूपं तस्य नियत धर्मः अस्ति येन एतेषां विशेष ज्ञानं भवति यथा जलस्य धर्मः स्नेहः अस्ति पृथ्व्याः धर्मः गन्धः अस्ति तादृश वायोः स्पर्शः अस्ति एतत् एतस्य स्वरूपम् अस्ति स्थूलं यद् दृश्यते स्वरूपम् अस्ति स्वरूपतः सा स्थितिः अस्ति भूतानाम् अनन्तरं सूक्ष्म स्थिति एतेषां सूक्ष्म रूपम् अस्ति तन्मात्राणि रूप रस गंध स्पर्श इत्यादि तन्मात्राणि सन्ति महाभूतानां तदेव कारणम् अस्ति स्थूल सूक्ष्म अनन्तरम् एतेषां अन्वयः अस्ति कथं स्थूल तन्मात्राणि कथम् उत्पन्नानि सन्ति तदा गुणेभ्यः त्रयः गुणः एतेषां अन्वयः अस्ति तथा च एतेषां प्रयोजनं किम् अस्ति भोगापवर्गः एवं पञ्चविध अर्थत्वात् अर्थेषु यदा संयमं कुर्मः तदा भूतजया भवति महाभूतानां स्थूलरूपम् अस्ति
उपदिश्यते यत् स्वरूपम् अस्ति तस्य विशिष्ट जलस्य यत् विशेष धर्मः अस्ति तादृशं स्वरूप तस्य धर्मः विशेष धर्म विशेष सूक्ष्मं तस्य तन्मात्राणि अन्वयः त्रयः गुणः तस्य तेभ्यः एव उत्पत्ति जाता अस्ति तस्य प्रयोजनं किम् अस्ति भोगः अपवर्गः च यदा एतेषु संयमं कुर्मः पञ्चसु अपि तदा भूतजयः भवति भूतविषये महाभूतानां विषये सर्वं योगी यातुं शक्नोति तेन अणिमादि सिद्धिनां प्रादुर्भावः भवति एकं भूतजयेन अणिमादि प्रादुर्भावः भवति काया संपत् भवति तथा च तद्धर्मानविघातश्च तद्धर्मानां नाम महाभूतानां धर्मात् अनविघातः भवति महाभूतानां धर्माणि न पीडयन्ति अस्मान् धर्माणि नाम यथा पृथ्वी अस्ति कठोरता अस्ति तर्हि सा कठोरता न पीडयति अस्मात् अस्मान् न बाधं न जनयति वयं बाधारहित्या अन्यत्र गन्तुं शक्नुमः तथैव जलमस्ति तत्र अस्माकं निमज्जनं न भवति वयं सुखेन तस्य उपरि अपि गन्तुं शक्नुमः एतादृशम् अस्ति तद्धर्मानविघातः कायसम्पत्तिः अग्रे सूत्रे वदति अणिमादि प्रादुर्भावः अणिमादि सूक्ष्मत्वं भवति लघिमा लघुत्वं भवति हल्कापन भवति तूलसदृशं भवति तथा आकाशगमनम् इत्यादिकं कर्तुं शक्नोति महिमा अस्ति विशालः विशालता वैशाल्यं विस्तारः इत्यादिकं पर्वताकारः भवितुं शक्नोति इत्यादिकं प्राप्ति यदिच्छति तत् प्राप्तुं शक्नोति प्राकाम्यम् इच्छापूर्त्यां बाधा न भवति वशित्वं महाभूतानि वशे भवन्ति यथा वयम् इच्छामः तथा तेषां चालनं कर्तुं शक्नुमः ईशित्वं वस्तूनाम् उत्पादनविनाशसामर्थ्यं भवति ईशित्वं भवति तथा च यत्र कामावसायित्वं यत्र कामावसायित्वम् अस्ति कामनापूर्तिः भवति सङ्कल्पपूर्तिः च भवति यादृशः सङ्कल्पः भवति तादृशः सङ्कल्पः शीघ्रमपि पूर्णः भवति यत्किमपि कामयते तस्य पूर्तिर्भवति एतत् अष्टसिद्धयः उक्ताः सन्ति अणिमादि एतेषां प्रादुर्भावः भवति भूतजयात् अथ च कायसम्पत् भवति किम् अस्ति कायसम्पत् रूपम् अस्ति लवण्यम् अस्ति बलम् अस्ति वज्रसंहननत्वानि कायसम्पत् एवं रूपं सुन्दरः दृश्यते कश्चित् तादृशं रूपम् अस्ति यथा मुखाकृति इत्यादिकम् अस्ति तत्र दृश्यते लावण्यं सर्वेषु अङ्गेषु सौन्दर्यं लावण्यं भवति तत् लावण्यं बलं बलस्य प्राप्तिः भवति वज्रसदृशी कठोरता अपि भवति अङ्गेषु केवलं लावण्यमात्रेण सुकोमलता इति न भवति लावण्यमपि भवति तथा च शरीरस्य सर्वाणि अङ्गानि कठोराणि अपि भवन्ति तादृशम् अस्ति एतस्य नाम कायसम्पत् भूतजयेन कायसम्पत् भवति अणिमादि सिद्धिः भवति तथा च भूतानां कारणतः बाधा न भवति एवं त्रिविधम् उक्तम् यथा पूर्वं भूतजयः भवति तत्र तु पञ्चसु यदा संयमं कुर्मः तदा भूतजय भवति तथैव इन्द्रियजय अपि उक्ता इन्द्रियजय अपि कथम् उक्तमस्ति यदा तस्य ग्रहणस्वरूपम् अस्मिता अन्वय अर्थवत्त्वम् इन्द्रियाणां पञ्चसु अवस्थासु संयमं कुर्मः तदा इन्द्रियजय भवति ग्रहणरूपम् इन्द्रियाणां यथा इन्द्रियगोलकम् अस्ति ग्रहणसमये यादृशं यादृशी वृत्तिः भवति इन्द्रियस्य नेत्रेन्द्रियस्य वृत्तिरूपग्रहणं तादृशं ग्रहणम् इन्द्रियाणां बाह्यरूपम् अस्ति तस्य स्वरूपमपि तादृशम् उक्तम् एषा तु इन्द्रियाणां स्वरूपावस्था अस्ति
इन्द्रियाणां प्रकाशकत्वं यथा नेत्रेन्द्रियस्य कार्यं प्रकाशकत्वं प्रकाशकत्वं स्वरूपं तादृशं स्वरूपमस्ति सूपावस्था। अस्मितावस्था इन्द्रियाणां उक्ता सा तु कारणमस्ति, इन्द्रियाणां कारणमस्ति, तत् अस्मिता अहंकारकारणता भवति यदा तस्य विषये तस्य अवस्थायाः अपि ज्ञानं भवति। पुनः अन्वयम् सत्रजस्तमः तयोगुणः तेषामेव कारणतः इन्द्रियाणि सन्ति। एवं यदा अर्थवत्त्वं पुरुषस्य भोगापवर्गः तर्हि इन्द्रियाणामपि पञ्चसु अवस्थासु यदा संयमं कुर्मः तदा इन्द्रियजय भवति। पूर्वं पञ्चसु अवस्थासु संयमं कुर्मः भूतानां तदा भूतजय उक्तम्। इन्द्रियजयकरणता उक्तं मनोजयं भवति, विकरणभावः भवति, प्रधानजयः भवति। त्रिविधानि फलानि इन्द्रियजयस्य उक्तानि सन्ति। मनोजवित्वम् अस्माकं शास्त्रेषु त्रयः शब्दः विशेषः आगताः सन्ति, तत्र गति वेगः जवः। गति अस्ति स्थित्यन्तरम्, यदा स्थिति परिवर्तिता भवति सा तु गति अस्ति। यदा तत्र शीघ्रं परिवर्तनं भवति अतिशीघ्रं तदा वेगः। यदा तत्र वयम् आकलनं कर्तुं शक्नुमः एतावति काले एतावत् दूरं गतवन्तः तर्हि एतस्य प्रतिक्षणं कियान् वेगः अस्ति, तादृश यदि सामान्य आकलनं न शक्येत तादृश अस्ति जवः। तस्मात् मनोजवित्वं भवति इन्द्रियजयकरणतः। यथा मनसः जवः अस्ति तादृश जवः भवति। विकरणभावः इन्द्रियाणां विना अपि ज्ञानप्राप्तिः भवति इति विकरणभावः उक्तम्। इन्द्रियाणां यत् ग्रहणं करणीयमस्ति इन्द्रियाणां विना एव विषयाणां ग्रहणं न शक्यते, परन्तु यदा इन्द्रियजय भवति तर्हि विकरणभावः भवति तथा च प्रधानजय भवति, प्रकृतौ अस्माकं जय भवति। अन्यत् अपि भवति, अन्यता ख्याति मात्रस्य सर्वभावाधिष्ठित्वं सर्वज्ञातृत्वं भवति। यदा सत्त्वस्य पुरुषस्य च अन्यता ख्याति भवति तदा सर्वविधज्ञानं भवति। अनन्तरम् उक्तम् एतत् सर्वं तद्वैराग्यादपि दोषबीजे कैवल्यं, यदा एतेषु विषयेषु अपि वैराग्यं भवति, नाम सर्वेषु विषयेषु वैराग्यं, तदा दोषबीजानां क्षयः भवति, तदा कैवल्यं भवति, कैवल्यस्थितिः भवति इति उक्तम्। तत्र पुनः सावधानं करोति अस्मान् भगवान् सूत्रकारः, स्थानीयोपनिमन्त्रणे सङ्गस्मयाकरणं पुनरानिकप्रसङ्गात्। यदा एतादृशी स्थितिः भवति योगिनः तदा स्थानि जना निमन्त्रणं कुर्वन्ति, आवयन्ति। लोके अपि यदा प्रतिष्ठा भवति तदा स्थानि जना ये तत्तत् स्थाने प्रमुखाः सन्ति ते सम्मानं कुर्वन्ति, अथवा एकान्तरे अपि ते योगिनाम् आवाहनं कुर्वन्ति। यदा योगी तादृशं भवति तदा तेषु विषयेषु सङ्गस्मयाकरणं, तत्र अस्माकम् आसक्तिः न भवेत्, सङ्गः न भवेत्, तथा च अहङ्कारः अपि न भवेत्, रागः अपि न भवेत् तेषु विषयेषु, पुनः पुनः माम् आह्वयेत इति, तथा च अहङ्कारः अपि न भवेत्, स्मयः अपि न भवेत्, समीचीनं मम कृते एतादृशं करोति तदैव आगच्छामि। नाम तेन किं पुनरनिष्टं भवितुं शक्नोति, पुनः अनिष्टं भवितुं शक्नोति, पुनरनिष्टप्रसङ्गात् एतत् न करणीयम् इति उक्ति। अनन्तरं विवेकजं ज्ञानं, क्षण तत् क्रमयोः संयमात् विवेकजं ज्ञानम्। अत्रापि
यथा वस्तुनाम परिणामनम भवति तदा अवस्था परिणामाः अस्माभिः अवलोकिता तदा प्रतिक्षणं तत्र परिणामनम भवति परिणामः भवति अस्मिन् क्षणे नूतन घटा उत्पन्ना एक क्षणानन्तरं तत्र पुरातनत्वम् आगच्छति कार्यानं वयं स्वीकृतवन्तः तदा कतिचन दिनानि नूतनं कार्यानं जनाः वदन्ति हां कदा क्रीतम् नूतनं कार्यानं भवतुं शुभ शुभ शुभकामना शुभाशय इत्यादिकं सर्वं वदन्ति किञ्चित् द्विमासानन्तरम् अस्तु हां कदा क्रीतं द्विमासा जाता समीचीनं पंच षड् मासा जाता तदा शनैः शनैः पुरातनं कार्यानं एकवर्षानन्तरं पुरातनं पञ्चवर्षानन्तरं अरे बहु पुरातनं कार्यानं जातम् एतत् कदा क्रीतम् इत्यादिकं परन्तु प्रतिक्षणं तत्र पुरातनत्वम् आगच्छति तदा एष क्षण अस्ति तेषां क्रमः अस्ति यदा कालः अस्ति कालः नाम समूहरूपेण नास्ति यथा समूह भवति अन्नस्य समूहन एक अञ्जुलिमितं चणकाः सन्ति तादृशः कालः नास्ति तत्र तु एकस्य क्षणस्य अनन्तरं द्वितीयक्षणः अस्ति तृतीयक्षणः चतुर्थक्षणः अस्ति तेषां क्रमः अस्ति पूर्वक्षणं समाप्तः भवति तदा द्वितीयक्षणस्य क्रमः तृतीयक्षणस्य क्रमः एवं भवति क्षणतत्क्रमयोः संयमात् विवेकजं ज्ञानं तदा विवेकजं ज्ञानं भवति यदा कालस्य विषये वयं क्षणक्रम विषयकं संयमं कुर्मः तदा विवेकजं ज्ञानं भवति इति तथा जातिलक्षणदेशैरन्यतानवच्छेदातुल्ययोस्तथा प्रतिपत्ति भवति जातिलक्षणदेशेन वयं भेदं कुर्मः कथं भेदं कुर्मः जातिकारणतः भेदः भवति यथा पूर्वं वयं दृष्टवन्तः घटः अस्ति पटः अस्ति घटः पटः द्वयोर्मध्ये भेदः अस्ति जातिकारणतः भेदः अस्ति लक्षणकारणतः भेदः अस्ति एकः वृक्षः लघु अस्ति एकः वृक्षः विशालः अस्ति तर्हि भेदं कर्तुं शक्नुमः वयम् अनन्तरं देशैः एकस्मिन् स्थाने एकः अस्ति द्वितीय स्थाने द्वितीयः अस्ति समानस्य अस्ति समानौ वृक्षौ स्तः तो परन्तु वयं वदामः तत्र चतुष्पथे वृक्षः अस्ति एषः तु अन्यत्र पर्वते वृक्षः अस्ति तर्हि द्वयोः मध्ये भेदः अस्ति एवं वयं भेदं कर्तुं शक्नुमः जातिकारणतः यदि पृथक् पृथक् जाति अस्ति तदा लक्षणकारणतः यदि जाति समाना अस्ति लक्षणं पृथक् पृथक् दृश्यते तदा वयं भेदं कर्तुं शक्नुमः एकः लघु अस्ति एकः दीर्घः अस्ति तथा च देशकारणतः यदि लघु दीर्घः अपि नास्ति जाति अपि समाना अस्ति परन्तु लक्षणं समाना अस्ति जाति समाना अस्ति तदा देशः पृथक् पृथक् अस्ति एकः एकस्मिन् देशे पूर्वदेशे एकः पश्चिमदेशे तदा अस्मिन् स्थाने एषः अस्ति तस्मिन् स्थाने सः अस्ति वयं भेदं कर्तुं शक्नुमः परन्तु यदि एतेषां भेदाः न सन्ति वस्तु तु तुल्यमेव अस्ति समानम् अस्ति ततः क्षणानां कारणतः तस्य प्रतिपत्ति भवितुं शक्नोति तस्य ज्ञानस्य नाम विवेकजं ज्ञानं विवेकज ज्ञानेन तदा वयं तस्य उपलब्धि कर्तुं शक्नुमः एवं विवेकजं ज्ञानम् अस्ति तदपि सति एतत् विवेकजं ज्ञानम् अस्ति तारकं सर्वविषयं सर्वथा विषयम् अक्रमं चेति विवेकजं ज्ञानं कीदृशं विवेकजं ज्ञानम् अस्ति तारकं तारयति संसारात् पारं नयति सर्वविषयं सर्वेषु विषयेषु अनेन स्पष्टा भवति सर्वथा विषयं सर्वथा अपि एतस्य सर्वप्रकारेण ज्ञानं भवति केवलम् एकदेशीयम् एकप्रकारकं न अक्रमं
सामान्येन वयं क्रमशः ज्ञानं कुर्मः सामान्यस्थितौ क्रम ज्ञानं भवति क्रमशः ज्ञानं भवति एतत् पूर्वं जातम् एतत् अनन्तरं जातम् तादृशं क्रमं परन्तु एषः भवति अक्रमं पूर्वापरक्रमं विना अपि एतेन स्पष्टता भवति तादृशम् एतत् विवेकजं ज्ञानं कारकं सर्वविषयं सर्वथा विषयम् अक्रमम् एवं यदा विवेकजं ज्ञानं भवति तदा सत्वस्य पुरुषस्य च शुद्धि साम्यं भवति सत्वस्य शुद्धि साम्यं नाम भूत इन्द्रिय विषयकम् अस्माकं पञ्चसु अवस्थासु संयमेन स्पष्टता भवति यत् वस्तुतः एतत् पारमार्थिक रूपेण त्रयाणां गुणानाम् एव परिणामः अस्ति इन्द्रियाणि अपि महाभूतानि अपि तदा स्पष्टता भवति इन्द्रियाणां मूलकारणं महत् अस्ति महतः तु प्रकृतिः अस्ति तदा सत्त्वविषये अस्माकं स्पष्टता भवति पुरुषः अस्ति पुरुषस्य अपि शुद्धि साम्यं भवति एतत् सर्वं यदा द्वयोः समानरूपेण शुद्धि भवति तदा कैवल्यप्राप्तिः भवति एतावत्पर्यन्तं विभूतिपादे उक्तं विभूतिपादानन्तरं भवति कैवल्यपादः कैवल्यपादः वदति जन्मौषधि मन्त्रतपसमाधिदाः सिद्धयः सिद्धयः पञ्चविधाः सन्ति जन्मना भवन्ति औषधि द्वारेण भवन्ति मन्त्रैः भवति तपसा भवन्ति समाधिद्वारेण भवन्ति सिद्धयः काश्चन जन्मना सिद्धया भवन्ति काश्चन औषधि माध्यमेन भवन्ति रुग्णा जाता अथवा कायाकल्प इत्यादिकं कुर्वन्ति तदा औषधि मन्त्रैः सिद्धया भवन्ति एकाग्रता भवति मन्त्राणां कारणतः तदा संयमः भवति एकाग्रता भवति तेन बहव्या सिद्ध्या प्राप्ता भवन्ति बहुवारं वयं पश्यामः किमपि कश्चित् बहु अर्थयुक्तं मन्त्रं न वदति परन्तु तस्य एकाग्रता तेन मन्त्रेण जाता तेन सिद्धिः भवति तपसा सिद्धया भवन्ति एव समाधिजाः अपि सिद्धयः उक्ता एव सन्ति एवं सिद्धयः सन्ति एताः उक्ता जात्यन्तरपरिणामः प्रकृत्या प्रातु दीर्घकरणी आसीत् स्क्रीन् मध्ये लघु आगता दोषः जात्यन्तरपरिणामः कथं भवति यदा प्रकृतेः आपूरं भवति आपूरं कथं भवति कस्यचित् जन्म पूर्वजन्म नाम इदानीं वर्तमानजन्मनि सहयोगी अभवत् तस्मिन् महत् सामर्थ्यम् आगतं पूर्वजन्मनि तादृशं न आसीत् कथम् एतत् सर्वम् आगतं तस्य चित्ते संस्कारा तु ते सर्वे आसन् कारणं तदस्ति परन्तु तस्मिन् बहिः यत् वयं पश्यामः तत् सर्वं कथं प्रकृतौ एतत् सर्वम् अस्ति तस्य आपूरणं जातं तस्मिन् तथैव औषधि माध्यमेन सिद्धया भवन्ति औषधिसेवनं कृतवान् तर्हि सम्यक् बलमागतं रोगस्य अपसारणम् अभवत् तत्सर्वमपि प्रकृतौ एतत् सर्वम् अस्ति तथा आपूरणं जातं तथैव मन्त्रेण तपसा समाधया निमित्तम् अप्रयोजकं पञ्चविधनिमित्तं यत् उक्तं जन्म औषधि मन्त्र तपा समाधि एतत् सर्वं तु अप्रयोजकम् अस्ति प्रकृतीनां नाम प्रकृति तु एतत् सर्वं प्रकृतिं तत्र न पूरयति न लेपयति तवति वर्णभेदः भवति एतेषां कारणतः वर्णभेदानाम् आवर्णस्य भेदनं भवति क्षेत्रिकवत् उदाहरणं दत्तमस्ति यथा कृषकः अस्ति सः कृषिक्षेत्रे कुत्रिणस्य निवारणं करोति तत्र जलसेचनम् इत्यादिकं करोति तदा पादपस्य वृद्धिः भवति तत्र सः किमपि भागता निपयति पादपे सस्येषु सः तु यत् तत्र वारणम् आसीत् वर्णं यत् करोति आवरणं करोति तस्य निवारणं करोति सः तथैव एतत्
निमित्त अस्ति पंच निमित्तानि सन्ति एतानि तु तस्य आवरणस्य विच्छेदं कुर्वन्ति तदा प्रकृतितः स्वयमेव तत्र पूर्ति भवति तेन सिद्धयः भवन्ति इति वदति। अग्रे तु एतवतेव डॉक्टर तुलसी भगिनी ह्यम प्रश्न प्रयती आसी त्र कथनम आसी चित्त विषय तो चित्त विषय अस्त चित्त तो सामान्यतः उक्तम अस्त अंताकरण योगवृत्ति अस्त विज्ञान भिक्षो यदि तस्य कथनम अस्त अंताकरण अस्ति चित्तम अंतःकरण सामान्यम् विज्ञान योगवार्ति के वति चित्तम अंतःकरण सामान्यम् सामान्य अंतःकरण मुख मुख दृष्टि बहुत अंतःकरण सामान्यम् नाम तत्र मनो बुद्धि अहंकारः चित्तम् एतत् सर्वं तु अंतःकरणम् अस्ति एतत् एव चित्तम् अस्ति किञ्चित् वयम् अनेन रूपेण अपि वयम् अवगन्तुं शक्नुमः यथा तत्र जिला अधिकारी भवति डिस्ट्रिक्ट मजिस्ट्रेट भवति सः तु कलेक्टर अपि भवति सः तु दण्डाधिकारी अपि भवति सः तु कार्यस्य निर्वाहकः अपि भवति तस्मिन्नेव सर्वाः शक्तयः निहिताः सन्ति एकस्मिन्नेव जने तथैव अन्तःकरणम् अस्ति तत्रैव सर्वाः शक्तयः निहिताः सन्ति तत्र मनः अपि तत्रैव अस्ति बुद्धिः अपि तत्रैव अस्ति चित्तं तत्रैव अस्ति अहंकारः अपि तत्रैव अस्ति योगदर्शनम् तस्य कृते चित्त शब्दं वदति सांख्यदर्शनम् बुद्धि शब्दं वदति तो एकमेव एतत् अस्ति चित्तम् अपि बुद्धि अपि एतत् अस्ति एतत् त्रिगुणात्मकम् अस्ति त्रयगुण सत्व रजस तम सत्व तु प्रकाशशील रजः क्रियाशील तमः स्थितिशील नियमनशील यथा उक्तं तथा स्थितिशील अस्ति तादृश एतेषां गुणानां स्वभावः अस्ति धर्मः अस्ति एतेषां एव प्रथमपरिणामः नाम महत् अस्ति महता एव व्यष्टिरूपेण अस्माकं चित्तम् अस्ति समष्टिरूपेण वैश्विकं नाम समष्टिचित्तम् अस्ति तत् तो चित्तस्य विषये एषा स्थितिः श्वः किञ्चित् चित्तस्य विषये इतोपि कतिचन विषयान् वयं चर्चयामः सर्वेभ्यः नमो नमः।